नमः। अष्टमोऽध्याय अक्षरब्रह्मयोग। अर्जुनोवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तमधिदैवं किमुच्यते। अधिजज्ञाः तथा कुत्र देहस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञोषि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते। भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः। अधिभूतं क्षरभावः पुरुषश्चाधिदैवतम्। अधिजज्ञोऽहमेवात्र देहे देहभृताम्बरम्। अन्तकाले च मामेव स्मरन् मुक्त्वा कळेवरम्। यः प्रयाति स मद्भावं जाति नास्त्यत्र संशयः। जं जं वापि स्मरन् भावं त्यजत्यन्ते कळेवरम्। तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्यत। मध्यर्पितमनोबुद्धिर्मामे वैश्यस्य संशयम्। अभ्यासयुगयुक्तेन चेतसानन्यगामिना परमां पुरुषं दिव्यं जातिपार्थानुचिन्तयन्। कविं पुराणं मनुशासितार मनोरणीयं च मनुस्मरेद्यहं। सर्वस्य धातारमचिन्त्यरूपमादित्यवर्णं तमसः परस्तान्। प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव। भ्रुवोर्मध्यं प्राणवावेश्य सम्यक् परं पुरुषोपेति दिव्यम्। यदक्षरं वेदविदो वदन्ति विशन्ति यच्चतुर्वीतरागाः। यदीक्षन्त ब्रह्मचर्यं चरन्ति सत्यपदं संग्रहिणं प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोहृदि निरुद्धज। मृज्ञाध्यायात्मनः प्राणमास्थितो योगधारणम्। ओमित्येकाक्षरं ब्रह्म दाहरन् नामनुस्मरन्। यः प्रयाति जयं देहं स जाति परमां गतिम्। अनन्यचेताः सततं यो मां स्मरति नित्यशः। तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनाः। मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं। नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः। आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन। मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। सहस्रयुगपर्यन्तमहद्ब्रह्मणो विदुः। रात्रिं योगसहस्रान्तान्ते होरात्रविदो जनाः। अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्तः रागमे। रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके। भूतग्रामः सैवायं भूत्वा भूत्वा प्रलीयते। रात्र्यागमे वसः पार्थ प्रभवत्यः रागमे। परस्तस्मात्तु भावन्यो व्यक्तव्यक्तात् सनातनः। यः स सर्वेषु भूतेषु नश्यश्चो न विनश्यति। अव्यक्तोऽक्षर इत्युक्तस्तमाहुः परमां गतिम्। यः प्राप्तं न निवर्तन्ते तद्धाम परमं मम। पुरुषः स परः पार्थ भक्त्या लभ्यस्वनन्यया। दस्यान्तःस्थानि भूतानि येन सर्वमिदं ततम्। यत्र काले तु नावृत्तिमावृत्तिं चैव योगिनः। प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभम्। अग्निज्योतिरः शुक्लः षण्मासोत्तरायणम्। तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः। धूमरात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम्। तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते। शुक्लकृष्णे गतिहेते जगतः शाश्वती मते। एकया जात्यनावृत्तिमन्यया वर्तते पुनः।
नैते श्रुतिपार्थदानं योगिमुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति तद्वम् इति श्रीमहाभारते श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण